संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। इस भाग में हम लोग क्रियापदों का एक वचन और बहुवचन रूप का अभ्यास करेंगे। नमो नमः। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां स्वागतम्। आरंभे मम परिचयं वदामि। मम नाम वेंकटरमणः। मम नाम वेंकटरमणः। भवतः नाम किम्? मम नाम हरीशः। भवतः नाम किम्? मम नाम सुशीलेन्द्रः। भवतः नाम किम्? मम नाम हरीशः। भवान् वदतु। मम नाम विश्वासः। भवत्याः नाम किम्? मम नाम मिथिला। मम नाम वेद। मम नाम दीपिका। अहं शिक्षकः। भवान् कः? अहं छात्रः। भवान् कः? अहं कार्यकर्ता। भवती का? अहं छात्रा। भवती का? अहं गृहिणी। समीचीनम्। भवान् उत्तिष्ठतु। भवान् उत्तिष्ठति। भवन्तः उत्तिष्ठन्ति। भवान् उपविशतु। भवान् उपविशति। भवन्तः उपविशन्ति। भवन्तः उपविशन्ति। भवती उत्तिष्ठतु। भवती उत्तिष्ठति। भवत्यः उत्तिष्ठन्ति। समीचीनम्। भवती उपविशतु। भवती उपविशति। भवत्यः उपविशन्ति। उत्तिष्ठति एकवचनम्। उत्तिष्ठन्ति बहुवचनम्। अहम् एकवचनं वदामि, भवन्तः बहुवचनं वदन्तु। अभ्यासं कुर्मः। अस्तु वा? उत्तिष्ठति। उत्तिष्ठन्ति। उपविशति। उपविशन्ति। हसति। हसन्ति। पठति। पठन्ति। लिखति। लिखन्ति। ये सब लट लकार प्रथम पुरुष एक वचन और बहुवचन के रूप हैं। यहाँ हम ध्यान पूर्वक उच्चारण के भेदों को सुनेंगे, जैसे कि गच्छति, गच्छन्ति, पठति, पठन्ति। इस प्रकार रूप परिवर्तन होगा। उपविशतु। उपविशन्तु। प्रार्थना। अहम् एकं वाक्यं वदामि, भवन्तः बहुवचनं वदन्तु। अभ्यासं कुर्मः। पुनरेकम् अभ्यासं कुर्मः। वदतु। वदन्तु। गायतु। गायन्तु। नृत्यतु। नृत्यन्तु। अहम् उपविशामि। अहम् उत्तिष्ठामि। वयम् उत्तिष्ठामः। वयम् उत्तिष्ठामः। भवन्तः उपविशन्तु। वयम् उपविशामः। अभ्यासं कुर्मः। अहम् गच्छामि। वयम् गच्छामः। अहम् पठामि। वयम् पठामः। अहम् लिखामि। वयम् लिखामः। अहम् हसामि। वयम् हसामः। ये लट लकार उत्तम पुरुष एक वचन और बहुवचन के रूप हैं। अब हम इन रूपों का एक बार अभ्यास देखेंगे। भवान् गच्छति। भवन्तः गच्छन्ति। भवती गच्छति। भवत्यः गच्छन्ति। इदानीम् अहं दर्शयामि, भवन्तः वदन्तु। भवान् गच्छति। भवन्तः गच्छन्ति। भवती गच्छति। भवत्याः गच्छन्ति। सः गच्छति। ते गच्छन्ति। एषः गच्छति। एते गच्छन्ति। कः गच्छति? ते गच्छन्ति। सा गच्छति। ताः गच्छन्ति।
समीचीनम् उत्तमम् तत् गच्छति तानि गच्छन्ति ये तत् गच्छति ये तानि गच्छन्ति किं गच्छति कानि गच्छति तिष्ठतु अहं गच्छामि वयं गच्छामः अहं गच्छामि वयं गच्छामः इदानीं पुनः एकम् अभ्यासं कुर्मः भवान् गच्छतु भवन्तः गच्छन्तु भवान् गच्छतु भवन्तः गच्छन्तु भवती गच्छतु भवत्याः गच्छन्तु सः गच्छतु ते गच्छन्तु एषः गच्छतु एते गच्छन्तु कः गच्छतु के गच्छन्तु सा गच्छतु ताः गच्छन्तु एषा गच्छतु एताः गच्छन्तु का गच्छतु का गच्छन्तु समीचीनम् उत्तमम् पुस्तकम् अस्ति पुस्तकम् अस्ति पुस्तकानि सन्ति एकं द्वे त्रीणि चत्वारि चत्वारि पुस्तकानि सन्ति अत्र कति पुस्तकानि सन्ति चत्वारि पुस्तकानि सन्ति समीचीनम् हरीश गणयतु एकं द्वे त्रीणि चत्वारि पञ्च कति अङ्कन्यः सन्ति पञ्च अङ्कन्यः सन्ति पञ्च अङ्कन्यः सन्ति समीचीनम् भवती वदतु एकं द्वे त्रीणि चत्वारि पञ्च षट् कति पर्णानि सन्ति षट् पर्णानि सन्ति उत्तमम् एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट कति चमसाः सन्ति 8 चमसाः सन्ति समीचीनम् अत्र कति बालकाः सन्ति प्रकाशः गणयतु एकं द्वे त्रीणि चत्वारि पञ्च षड् सप्त अष्ट नव नव छात्राः सन्ति पाण्डवाः कति जनाः पाण्डवाः पञ्चजनाः कौरवाः कति जनाः कौरवाः षड्जनाः वर्षे कति मासाः सन्ति वर्षे 12 मासाः सन्ति उत्तमम् मासे कति दिनानि सन्ति मासे 30 दिनानि सन्ति पक्षे कति दिनानि सन्ति पक्षे 15 दिनानि सन्ति अहम् उत्तरं वदामि भवन्तः प्रश्नं पृच्छन्तु उदाहरणं वदामि अत्र 30 जनाः सन्ति अत्र कति जनाः सन्ति इति भवन्तः पृच्छन्तु अत्र 30 जनाः सन्ति कति जनाः सन्ति 30 चित्राणि सन्ति कति चित्राणि सन्ति 30 दन्ताः सन्ति कति दन्ताः सन्ति समीचीनम् अब आप लोग जान गए होंगे कि संस्कृत में कति शब्द का अर्थ कितना है। एषः दण्डः एषः हस्तः दण्डः हस्तः दण्डः हस्ते अस्ति दण्डः हस्ते अस्ति दण्डः कुत्र अस्ति हस्ते अस्ति समीचीनम् एषः आसन्दः एषः कः आसन्दः दण्डः कुत्र अस्ति आसन्दे अस्ति उत्तमम् एषः स्यूतः एषः स्यूतः कूपी कूपी कुत्र अस्ति कूपी स्यूते अस्ति उत्तमं समीचीनम् एतत् किम् धनम् एषः कोशः एषः कोशः
धनं कुत्र अस्ति? धनं कोशे अस्ति। समीचीनम्। वार्ता पत्रिकायाम् अस्ति। वार्ता पत्रिकायाम् अस्ति। वार्ता कुत्र अस्ति? वार्ता पत्रिकायाम् अस्ति। समीचीनम्। स्थालिका। फलं कुत्र अस्ति? फलं स्थालिकायाम् अस्ति। जलं कूप्याम् अस्ति। जलं कूप्याम् अस्ति। जलं कुत्र अस्ति? जलं कूप्याम् अस्ति। उत्तमम्। अंगुलीयकम्। अंगुलीयकम्। अंगुलीयकम् अंगुल्याम् अस्ति। अंगुल्याम् अस्ति। अंगुलीयकं कुत्र अस्ति? अंगुलीयकम् अंगुल्याम् अस्ति। हस्ते, आसन्दे, स्यूते, कोशे, पत्रिकायाम, स्थालिकायाम, कूप्याम, ये सब सप्तमी विभक्ति के रूप हैं जिनका अर्थ है आधार या अधिकरण, जैसे कि हाथों में, कुर्सी पर, पत्रिका में। इन अर्थों में सप्तमी विभक्ति का रूप है। इदानीम् एकम् अभ्यासं कुर्मः। अहं पत्रं दर्शयामि। वृक्षः वृक्षे। वृक्षः वृक्षे। इदानीं वदन्तु। आपणे। आपणः आपणे। वित्तकोशे। पुनः वदन्तु। वित्तकोशे। विद्यालये। पुस्तके। हिमालयः हिमालये। विद्यालयः विद्यालये। मार्गः मार्गे। आसन्दः आसन्दे। नगरे। मन्दिरे। स्थालिकायाम्। स्थालिकायाम् स्थालिकायाम्। सञ्चिकायाम्। पेटिकायाम्। कूप्याम्। पुनः वदन्तु। कूप्याम्। घट्याम्। अङ्कन्याम्। लेखनी लेखन्याम्। समीचीनम्। उत्तमम्। इदानीं पुनः एकम् अभ्यासं कुर्मः। स्यूतः पुस्तकम् अस्ति। पश्यन्तु, वाक्यं वदामि। स्यूते पुस्तकम् अस्ति। वदन्तु। स्यूते पुस्तकम् अस्ति। ग्रामे गृहम् अस्ति। वाटिकायां फलम् अस्ति। शालायां शिक्षकः अस्ति। लेखन्यां मती अस्ति। नद्यां मीनः अस्ति। समीचीनम्। इदानीम् अहं शब्दद्वयं वदामि, भवन्तः मिलित्वा वदन्तु, योजयित्वा वदन्तु। लख्नौ उत्तरप्रदेशः। वदन्तु। लखनौ उत्तरप्रदेशे अस्ति। पुनः वदन्तु। लखनौ उत्तरप्रदेशे अस्ति। भोपाल मध्यप्रदेशः। भोपाल मध्यप्रदेशे अस्ति। मुम्बै महाराष्ट्रम्। मुम्बै महाराष्ट्रे अस्ति। मैसूरु कर्णाटक। मैसूरु कर्णाटके अस्ति। बहु समीचीनं, बहु उत्तमम्। इदानीं भवन्तः एकैकं वाक्यं कथयन्ति वा? समीचीनं। कः वदति आरम्भे? ओहो, भवान् वदतु। लेखनी आपणे अस्ति। उत्तमम्। शिक्षकः विद्यालये अस्ति। समीचीनं। गोपालः ग्रामे अस्ति। फलं वृक्षे अस्ति। उत्तमं। गृहिणी गृहे अस्ति। समीचीनं। देवालयः ग्रामे अस्ति। भवती वदतु। दन्ताः मुखे सन्ति। एकम् अभ्यासं कुर्मः। मम गृहं भारतदेशे अस्ति इति वदामि। भवन्तः भारतदेशे कुत्र अस्ति इति पृच्छन्तु।
पृच्छतु। भवतः गृहं कुत्र अस्ति? मम गृहं भारतदेशे अस्ति। भारतदेशे कुत्र अस्ति? भारतदेशे कर्णाटकप्रदेशे अस्ति। कर्णाटकप्रदेशे कुत्र अस्ति? कर्णाटकप्रदेशे बेङ्गळूरुनगरे अस्ति। बेङ्गळूरुनगरे कुत्र अस्ति? बेङ्गळूरुनगरे विद्यारण्यपुरे अस्ति। विद्यारण्यपुरे कुत्र अस्ति? विद्यारण्यपुरे पञ्चम मुख्यमार्गे अस्ति। पञ्चममुख्यमार्गे कुत्र अस्ति? पञ्चम मुख्यमार्गे दशम उपमार्गे अस्ति। दशमोपमार्गे कुत्र अस्ति? दशम उपमार्गे तृतीय भवने अस्ति। तृतीयभवने कुत्र अस्ति? तत्रैव अस्ति। अब हम एक दृश्य देखेंगे जिसके संभाषण में सप्तमी विभक्ति का रूप है। भगिनी, सारनाथः कुत्र अस्ति? सारनाथः बिहारे अस्ति। बिहारे अस्ति? सत्यं वा? पश्यामि। न, उत्तरप्रदेशे अस्ति। अहो, उत्तरप्रदेशे अस्ति। अहं पञ्चवादने उत्तिष्ठामि। भवान् कदा उत्तिष्ठति? अहं पञ्चवादने उत्तिष्ठामि। भवान् कदा दन्तधावनं करोति? अहं सार्धसप्तवादने अहं सार्धसप्तवादने दन्तधावनं करोमि। वदतु। अहं सार्धसप्तवादने दन्तधावनं करोमि। भवान् कदा योगासनं करोति? अहम् 8 योगासनं करोमि। भवान् कदा विद्यालयं गच्छति? अहम् 8 विद्यालयं गच्छामि। भवती कदा विद्यालयं गच्छति? अहं 9 विद्यालयं गच्छामि। समीचीनं। भवती कदा पूजां करोति? अहं 7 पूजां करोमि। इदानीं कदा इति शब्दम् उपयुज्य प्रश्नं पृच्छन्तु। अहम् उत्तरं वदामि। प्रकाशः पृच्छतु। भवान् कदा पूजां करोति? अहं 5 वादने पूजां करोमि। पृच्छतु। भवान् कदा क्रीडति? अहं न क्रीडामि। भवान् कदा उत्तिष्ठति? अहं 4 वादने उत्तिष्ठामि। भवान् कदा उपहारं स्वीकरोति? अहं 7 वादने उपहारं स्वीकरोमि। भवान् कदा महाविद्यालयं गच्छति? अहं 8 वादने विद्यालयं गच्छामि। भवान् कदा योगासनं करोति? अहं सार्ध 5 वादने योगासनं करोमि। अब आप समझ गए होंगे कि कब शब्द के लिए कदा का प्रयोग किया जाता है। अब आप लोग इसके बारे में एक अभ्यास देखें। गोपालः इति एकः बालकः अस्ति। गोपालस्य दिनचरी अत्र अस्ति। इदानीम् अहं चित्रं दर्शयामि, भवन्तः वाक्यं वदन्तु। अस्तु वा? षड्वादने उत्तिष्ठति। वदतु। गोपालः षड्वादने उत्तिष्ठति। समीचीनम्। गोपालः सपादषड्वादने दन्तधावनं करोति। उत्तमम्। गोपालः सार्धषड्वादने प्रातःभोजनं करोति। वदतु, पुनः वदन्तु। गोपालः सार्धषड्वादने योगासनं करोति। समीचीनम्। गोपालः पादोनसप्तवादने स्नानं करोति। न पादोन 8 वादनं। वदन्तु इदानीं। पादोन 8 वादनं। पूर्णवाक्यं वदन्तु। गोपालः पादोन 8 वादने स्नानं करोति। उत्तमं, समीचीनम्। गोपालः सार्ध 8 वादने अल्पाहारं स्वीकरोति। गोपालः 9 वादने शालां गच्छति। इदानीम् अहं प्रश्नं पृच्छामि, वदन्तु। गोपालः किं करोति? वदतु।
गोपालः सार्धषड्वादने योगाभ्यासं करोति। उत्तमम्। भवान् वदतु किं करोति? गोपालः सार्ध अष्टवादने अल्पाहारं स्वीकरोति। अल्पाहारं स्वीकरोति। पुनः वदतु। गोपालः सार्ध अष्टवादने अल्पाहारं स्वीकरोति। समीचीनं। भवान् वदतु। गोपालः नववादने शालां गच्छति। पुनः वदतु। गोपालः नववादने शालां गच्छति। उत्तमं, समीचीनम्। इदानीं वयम् एकं सुभाषितं शृणुमः। वज्रादपि कठोराणि मृदूनि कुसुमादपि वज्रादपि कठोराणि मृदूनि कुसुमादपि लोकोत्तराणां चेतांसि को हि विज्ञातुमर्हति। वज्रादपि कठोराणि मृदूनि कुसुमादपि लोकोत्तराणां चेतांसि को हि विज्ञातुमर्हति। को हि विज्ञातुमर्हति। को हि विज्ञातुमर्हति। श्रुतस्य सुभाषितस्य अर्थः एवम् अस्ति। महापुरुषाणां, महापुरुषाः जानन्ति किल, महापुरुषाणां चेतांसि, चेतांसि मनांसि कदाचित् वज्रादपि कठोराणि भवन्ति, कठोरं भवति वज्रादपि। कदाचित् कुसुमादपि मृदूनि भवन्ति। कुसुमं नाम पुष्पं, पुष्पादपि मृदूनि भवन्ति। अतः सुभाषितकारः वदति महापुरुषाणां चेतांसि कः ज्ञातुं शक्नोति इति प्रश्नां पृच्छति। महापुरुषाणां चेतांसि ज्ञातुमेव न शक्नुमः इति अस्य सुभाषितस्य अर्थः। तात्पर्य, महापुरुषों का हृदय समय अनुसार वज्र से भी कठोर तथा फूलों से भी कोमल होता है। उन लोगों का मन कौन जान सकता है, अर्थात कोई भी नहीं। गंगातीरे एकः साधुः अस्ति। सः सज्जनः, सर्वदा परोपकारं करोति, दयालुः अपि आसीत्। सः यः कोऽपि आगत्य सहायं पृच्छति चेत् सः परोपकारं करोति। एकः बालकः आगत्य किमपि पृच्छति, तस्य सहायं करोति। एकदा सः साधुः स्नानार्थं गंगानदीं गच्छति। गंगानदीं गच्छति। सः गंगानद्याम् अवतरति, स्नानं करोति। तदा प्रवाहे एकः वृश्चिकः आगच्छति। महान् प्रवाहः अस्ति। तदा एकः वृश्चिकः आगच्छति। वृश्चिकस्य स्वभावः दंशनं, दुष्टस्वभावः। सः वृश्चिकः तत्र तस्य समीपम् आगच्छति। तदा सः साधुः वृश्चिकः रक्षणीयः इति चिन्तयति। सः साधुः वृश्चिकं गृह्णाति। सः वृश्चिकः बहुवारं तस्य हस्तं दशति। एकवारं सः त्यजति, पुनः दशति, पुनः गृह्णाति, दशति। तथापि सः साधुः वृश्चिकं न त्यजति, सम्यक् गृह्णाति। अत्र
तटम् आनेतुं प्रयत्नं करोति। सः साधुः वृश्चिकं त्यजति, पुनः चिन्तयति एषः वृश्चिकः रक्षणीयः इति। सः वृश्चिकं पुनः गृह्णाति, सावधानं नदीतटम् आनयति। तत्र एकः पुरुषः सर्वं पश्यन् भवति। साधुं सः किं करोति इति पश्यन् भवति। तदा सः पुरुषः पृच्छति, भोः किमर्थं वृश्चिकं रक्षति, सः दशति किल इति। तदा साधुः वदति, भोः तस्य स्वभावः सः दुष्टस्वभावः, मम स्वभावः परोपकारः। क्षुद्रः जन्तुः सः यथा स्वस्वभावं न त्यजति, तथा अहं मनुष्यः मम स्वस्वभावं कथं त्यजामि इति सः साधुः तं वदति। सज्जनस्य स्वभावः कीदृशः भवति किल? कथायाः अर्थः ज्ञातः खलु? समीचीनं, धन्यवादः, नमो नमः।